ॐ गजाननं भूतगणादिसेवितं कपीतजम्बोफलचारुभक्षणम् उमासुतं शोकविनाशकारकं नमामि विघ्नेश्वरपादपङ्कजम्। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वर गुरुर्साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। परमेष्ठि गुरुवे नमः। जगद्गुरुवे नमो नमः। ॐ हस्ते मादाय अक्षतान् पुष्पाणि धृत्वा स्वस्तिवाचनं पठेयुः। हरिः ओम। भद्रं कर्णे देः शृणुयाम देवा भद्रं भजेम च वृजत्राः स्थिरैरङ्गैस्तुष्टुवागुंसस्तनूभिर्वशेमहि देवहितं जदायुः। शतमिन्नु शरदो अन्ति देवा जत्रा नश्चक्रा जरसं तनो नम पुत्रासो जत्र पितरो भवन्ति मानो मर्यारेकदायुर्गन्धो अदितिर्द्योरदितिरन्तरिक्षमदितिर्माता सपिता सपुत्रः विश्वे देवा अदितिः पञ्चजना अदितिर्जातमदितिर्जनित्वं शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्ति शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगो शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रदाव्यो भयन्नः पशुभ्यः गणानन्त्वा गणपतिगुं हवामहे प्रियाणन्त्वा प्रियपतिगुं हवामहे निधीनन्त्वा निधिपतिगुं हवामहे पशो मम अहमजानि गृवधमा त्वमजानि गृवधम् अम्बे अम्बिकें बालिके नमानयति कश्चन ससति स्वगः सुभद्रिका गां पीलवासिनीं। ॐ श्रीमन्महागणाधिपतये नमः।